प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ नमो भगवते वासुदेवाय। अथ ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन गदितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसम्प्रदामि भगवद्गीते भगवद्वेषिणीम्। नमोऽस्तुते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रसन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतरुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजटा गान्धारनीलोत्पला शल्यग्रावतीरूपेण वरणी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी स्तोतीर्णा खलु पाण्डवैरनदी कैवर्तकविकेशवः। पाराशर्यवतः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितं। लोके सज्जनषट्पदैः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमलपर्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मवरुणेन रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुर्सुरासुरगणा देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवः चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः। अस्माकं तु विशिष्टा एतानि भोजा द्विजोत्तमा नायका मम सैन्यस्य सन्नाद्धं रणनीमिते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा
अयमेषु सर्वेषु यदा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन्नाशं कुरु वृद्धं सिंहनादं विनाद्यश्च शङ्खं रत्नोत्प्रतापवान् रथसिंहाश्च वीर्याश्च पणमानकगोमुखः सहसैवाभ्यहन्यन्तः शब्दस्तूलो भवत् ततश्रीते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदह्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौर्णं कर्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकी च पराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् तन्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानपेक्षेऽहं ययेतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पाण्डवश्रेतान् समवेतान् कुरुनिति तत्रावश्य स्थितान् पार्थान् पितॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा शशिरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् नमस्कृतान् कृपया परयाविष्टो विषीदन्यतमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णायुयुक्तं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसदे हस्तात्यक्षैव परिगण्यते न च शक्नोम्यवस्थातुं द्रवतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तरिमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्य पितरः पुत्रः तथैव च पितामहः मातुलः शशिरः पौत्रः शाला सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि नतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतो किं नु महि
आत्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो व्यासो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य सुखम् इन्द्रियाणां विचरतं यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाम विवाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानमचलप्रविष्टं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् भूमां शरति निःस्पृहः निर्ममो निरहङ्कारः समाधिमधिगच्छति एषा ब्राह्मी स्थितिपादानेन प्राप्यविमुह्यते श्रीवासमन्तकाले ब्रह्मनिर्वाणपञ्चते हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चिच्छ्रणमपि जातुतिष्ठत्य कर्मकृत् कारयते वशः कर्म सर्वं प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य आसे मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते यस्येन्द्रियाणि मनसा नियम्य रतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः विशिष्यते नियतं कुरु कर्मत्वं कर्मज्ञायो ह्यकर्मणः शरीरयात्राभिचरेण प्रसिद्धेन कर्मणः यज्ञात् कर्मणो यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सः यज्ञः प्रजा सृष्टा पुरोवाच प्रजापतिः अनेकप्रसविश्वब्दं देशमुत्कृष्णकामधुक् देवान् भावयतानेन ते देवा भावयन्तु मां परस्परं भावयन्तः श्रेयःकरमार्जित इष्टान् भोगान् यो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायेभ्यो यो भुङ्क्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः मुदते ते दुःखं पापा ये पच्यन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्यसम्भवः यज्ञात् भवति पर्जन्यो यज्ञात् समुद्भवः परमब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अगायुर्निद्रया रामो मोघं पार्थ स जीवति यस्मात् परति वेदस्य दामातृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य बुद्धिर्नातो नाकृतेन कश्चन न चास्य सर्वभूतेषु कश्चिदत्र तस्मात् सततं कार्यं कर्म समाचर
स्थिताजनकादयः लोकसङ्ग्रहमेवापि सम्पश्यं कर्तुमर्हसि यद्यदाचरति श्रेष्ठः सकलदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवर्तनं वक्तव्यं वर्त एव च कर्मणि यदि ज्ञानं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्णानुवर्तन्ते मनुष्याः पार्थ सर्वशः
चित्तक्ष उदासीनो गतव्यः सर्वारम्भ परित्यागी यो न भक्तस्य मे प्रियः यो न पश्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी समे प्रियः समशत्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसंगविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेता स्थिरमती भक्तिमान् मे प्रियोऽतः ये तु धर्म्यामिदमिदं यदौ तं पर्युपासते श्रद्धावान् मत्परमः भक्तस्तेतीव मे प्रियः हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे राम हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः। क्षेत्र क्षेत्रज्ञ विभाग योगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्या विधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृशा यद्विकारि यदक्षये तयो यत्प्रभावच्च तत्समासेन मे शृणु। ऋषिभिर्बाहुरागीतं छन्दोभिर्वेदितम्
वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। गुणत्रय विभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गतः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागतः। सर्वेऽपि नोपजायन्ते प्रलये न विदन्ति च। मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं। सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्म महायोनिः अहं बीजप्रदपिता। सप्तं रजस्तमैति गुणा प्रकृतिसम्भवः। निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशं विनामयम्। सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम्। तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां। तमसज्ञानं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्रापि तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति रजः कर्माणि भारत। ज्ञानमावृत्य उत्तमः प्रमादे सञ्जयत्युता। रजः समस्ताभिभूयः सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तदा। सर्वकालेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् सत्यमित्यथा। लोभः प्रवृत्तिरारम्भः कर्मणां शमस्पृहा। रजस्येतानि जायन्ते विवृते भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृते गुरुनन्दन। यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत्। तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते। तदा प्रलीनसंस्मृति मूढयोनिषु जायते। कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलम्। रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वं सञ्जायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसो भवतो ज्ञानमेव च। पूर्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा। जगन्यगुणवृत्तिश्च अधो गच्छन्ति तामसः। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रिं देहे देहसमुद्भवान्। जन्म मृत्युजरा दुःखे विमुक्तो विषमश्नुते। अर्जुनोवाच कैर्लिङ्गैः गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् त्रिगुणानिति वर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव। न द्वेष्ट सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनो गुणैर्यो न विचाल्यते। गुणा वर्तन्ते इत्येव योगनिष्ठते यते। समदुःखसुखसमलोष्टाश्मकाञ्चन। तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुतिः। मानवो मानवोस्तुल्यो तुल्यो मित्रविपक्षयो। सर्वारम्भपरित्यागी गुणातीतः स उच्यते। माच्ययो व्यभिचारेण भक्तियोगेन सेवते। सगुणः समद्विद्वैतं ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठानामृतस्य च शाश्वतस्य च धर्मस्य सुखैकैकान्तिकस्य च। हरि ओम् तत्सदिति। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण कृष्ण कृष्ण
శ్రీనివాస్ గారిని ఎన్టీవీ సీనియర్ పాత్రికేయులు వారిని వేదిక మీదకి ఆహ్వానిస్తున్నాం. అదేవిధంగా హరిప్రసాద్ గారు మరియు ఒకసారి వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. మీరు ఒకసారి లేచి కూర్చున్న వాళ్ళందరికీ మా చిన్న సత్కారాన్ని వారికి అందజేసి మళ్ళీ ప్రారంభించమని కోరుతున్నాను. హరిప్రసాద్ గారు, కృష్ణ గారు వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. వీరు అభినవ కృష్ణుడు అవార్డు గ్రహీత, కృష్ణ పాత్రధారి. ఇప్పుడు నాటక పోటీలకు జడ్జిగా వ్యవహరిస్తున్నారు. వారిని కూడా వేదిక మీదకి రావాల్సి కోరుతున్నాను. పరమేశ్వర గారు ఒక్కసారి వచ్చుకోండి. పరమేష్ గారు, ముందుకు రండి. బ్యాగ్ వెనక పెట్టు సార్, వాళ్ళకే ఇవ్వండి. కృష్ణ గారు, మీరు కూడా ఇటు సైడ్ రండి. మీరు సంతోష్ గారు అంటే రండి. వారికే నందినక్క, మీరు ఆగండి. కృష్ణ ఇక్కడ కొద్దిగా ఫోటో తీస్తాం. పట్టుకోండి. తర్వాత నందిని అక్క, మీరు ఎవరెవరైతే ఉన్నారో వాళ్ళని పిలిచి మీరు సన్మానించండి. వాళ్ళ పక్కన ఫోటోకు నిలబడతారు. హరిప్రసాద్ గారు, వారికి శాల్వాలు ఇచ్చేయండి. ఒక లైన్ నుంచి వచ్చేది, ఈ సైడ్ నుంచి రండి, ఒక లెఫ్ట్ నుంచి ఇట్లా. कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। पुरुषोत्तमप्राप्तियोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुर
पुरुषो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहितः अनेकचित्तविभ्रान्तः मोहजालसमावृतः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितः शब्दादनमानमदान्वितः यजन्ते नाम यज्ञस्ते दम्भेनाभिपूर्वकम् अहङ्कारं बलं दर्पं कामक्रोधं च संश्रिता मामापरदेहेषु प्रतिष्ठन्तो विसूयका तानामनुष्ठकुरुणा संसारेषु नराधमान् आसुरीष्वेन योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मां प्राप्येव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तदा लोभः तस्मादेतत्रयं त्यजे एतैर्विमुक्तकौन्तेय तमोद्वारे त्रिविघ्नरा आचार्याय मनश्चेय ततो याति परां गतिम् रसशास्त्रविदुरुत्सृज्य वर्तते कामकारतः रससिद्धिमवाप्नोति रसकं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमर्हसि हरि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविदुमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा दुःखा कृष्णा सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धं सैव सा यजते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतं गणांश्चान्ये यजन्ते कामसाधना अशास्त्रविहितं घोरं लभ्यन्ते येन भोजनः दम्भाहङ्कारसंयुक्ता कामरागबलान्वितः दर्शयन्तः शरीरस्थं भूतग्राममेतसः मां चैवान्तः शरीरस्थं तां विद्यासनिश्चयान् आहारस्तस्य सर्वस्य त्रिविधा भवति प्रिया यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु। आयुषसत्त्वबलारोग्य सुखप्रीतिविवर्धना तस्या सिद्धा स्थिरा वृद्ध्या आहारः सात्विका प्रिया कट्वं बलवान् कृष्णा कृष्णकृष्णाविदाहिनः आहारा राजसश्रेष्ठा दुःखशोकामयप्रदा यातयामं तदरसम्भूतिपर्येष्यञ्चये उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञो विधिदुष्टो य युज्यते यश्चाद्यमेवेति मनः समादाय सात्विका अभिसन्धाय दुर्बलं दम्भादमपि चैतयत् युज्यते परतश्रेष्ठा तं यज्ञं विद्धि राजसं विधिहीनमसुषाणमग्रवीणमदर्शनं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्रज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियं गच्छयत् स्वाध्यायव्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादसौम्यत्वं मौनमात्मानिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते
हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं। त्यागस्य च ऋषिकेश पृथक् केशिशोधन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा। त्याजं दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपकर्माणि त्याजमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपकर्माणि त्याजं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यापि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य च संन्यासः कर्मणो नोपपद्यते। मोहकस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशः यत्यजेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन। सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट कुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृतं शक्यं त्यक्तुं कर्माणि शेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टमिष्टं च द्विविधं कर्मणः फलम्। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि बोध मे। साङ्गे उदार्थे प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तदा कर्ता करणं च पृथग्विधम्। विविधाश्च गुणचेष्टा दैवं चैव प्रपञ्चमम्। शरीरवाङ्मनो वेद्यत्कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं क्रिया। पश्यत्यप्रभुतेत्वा न स पश्यति दुर्मतिः। यस्य नामकृतो भावो बुद्धिरस्य स न विद्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधा कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदता। रोचते गुणसाङ्ख्येन यदा वर्षणुतान्यपि। सर्वभूतेषु येनैकं भावमव्यवीक्ष्यते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन ज्ञानं नानाभावं तद्विदाम्। वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णवदे तस्मिन् कार्ये सक्तमहैतुकम्। अतः कल्पवदल्पं च तत्तामसमुदावृतम्। नियतं सङ्गरहितामरागद्वेषतकृतम्। अफलापेप्सुना कर्म यत्तस्सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः प्रेरे बहुलायासं तद्राजसमुदावृतम्। अनुबन्धं त्रयं हिंसाम् अनपेक्षा च पौरुषम्। मोहाकारं कर्म यत्तस्तामसमुच्यते। मुक्तसङ्गो न संवादे मृत्युसह समन्वितः। सिद्धसिद्धोर्निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः। हर्षशोकान्विता कर्ता राजसः परिकीर्तितः। अयुक्ता प्रकृतिस्तब्धा शतो नैष्कृतिकोलसा। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु। रोचमानमशिष्येण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्ये कार्ये मया भये। बन्धं मोक्षश्च या वेद्य बुद्धिः सा पार्थ सात्विकी। यया धर्मम् अधर्मं च कार्यं च कार्यमेव च। एतावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तामसा वृथा। सर्वार्थां विपरीता च बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रिया। योगज्ञानविचारण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया
भयं शोकं विषादं मदमेव च अविमुच्यन्ते दुर्मेधासापाततामसि सुखं विज्ञानं विविधमेव चर्षः अभ्यासाद्रमते यत्र दुःखं चन्दने गच्छति यत्तदग्रे विषमिवा परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगं यत्तदग्रे मृतोपमं परिणामे विषमिवा तत्सुखं राजसंस्कृतं यदग्रे चानुबन्धे च स्वमोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा देवेषु वा पुनः सर्वं प्रकृतिरेवमुक्तं यदेवी सा प्रविद्गुणैः ब्रह्मणः क्षत्रियवशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्षं युद्धे चापरिपालनं ज्ञानमीश्वरभावस्य क्षात्रं कर्म स्वभावजं ऋषियो रक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परित्यागं धर्म शूद्रस्यापि स्वभावजं स्वे कर्मण्यनिरता संसिद्धिर्लभते नरः स्वकर्मनिरता सिद्धिं यदा विन्दति तच्छृणु यत्र प्रवृत्तिभूतानां येन सर्वमिदं कृतं सकर्मणा तदभ्यस्य सिद्धिं विन्दति मानवः श्रेयान् सधर्मो विगुणः परधर्मास्वनुष्ठितः स्वभावनियतं कर्म कुर्वन् आप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भयोगेन धूमेन अग्निरिवावृता असक्तं बुद्धि सर्वत्र जितात्मा विगतस्पृह नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यदा ब्रह्मा तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो वृत्त्यात्मानं नियम्य च श्रद्धादीनि शिरां त्यक्त्वा रागद्वेषौ विरस्य च विवेकसेविकाय मानसा ज्ञानयोगपरो नित्यं वैराग्यं समवासना अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममशान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामभिजानाति यावन्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वन्नो मद्गपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमाश्रित्य मच्चित्ता सततं भव मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् करिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि निरहङ्कारमाश्रित्य न योत्स्यति मन्यसे निवेशव्यवसायस्य प्रकृतिः स्वामियोक्ष्यति स्वभावजेन कौन्तेय निबन्धासेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति ब्रह्मणः सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् शान्तिस्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमज्ञातं गुह्यागुह्यतरं मया विभूषेतदशेषेण यदेच्छसि सदा कुरु सर्वगुह्यातमं भूया शृणु मे परमं वच इष्टोऽसि मे दृढमिति यतो वक्ष्यामि ते हितं मन्मना भव
धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम। हरि ओम। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे అవునవును సార్ ओम नमो भगवते वासुदेवाय ओम श्री कृष्ण परब्रह्मणे नमः। అవునవును తెలుగు యూనివర్సిటీలో श्रीमद्भगवद्गीता ఎన్టీఆర్ ఆడిటోరియం अध्यायः अर्जुन विषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सव मामका पाण्डवश्चैव किम कुर्वत सञ्जय। ओम नमो भगवते वासुदेवाय ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीगीता महत्यं धरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धं बुध्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धं बुध्यमानोऽपि गीताभ्यासरतः सदा समुक्तः सखी लोके कर्मणा नोपलिप्यते महापापादिपापानि गीताध्यानं करोति चेत् प्रतिस्वर्शनं रघुपति गीताया पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि गीतानि प्रयागादीनि तत्र वै सर्वे देवाः ऋषयो योगिनः पन्नगाश्च ये गोपाल गोपिका वापि नारदोद्धव पार्षदै सह योगाय देशीत्रं यत्र गीता प्रवर्तते यत्र गीता विचारस्य पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवासामि सदैव हि गीताश्रयोऽहं तिष्ठामि गीता मे चोत्तमं गृहम् गीता ज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहम् गीता मे परमा विद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षरा विद्या समित्या चिदानन्देन कृष्णेन प्रोक्ता संस्कृतोऽर्जुनं वेदत्रयी परानन्दा तत्त्वार्थज्ञानमञ्जसा योऽष्टादशनित्यं नरो निश्चलमानसः ज्ञानसिद्ध्यं स लभते ततो याति परं पदम् पाठे समर्थसम्पूर्णे तदाब्दं पाठमाचरे तदा गोदानजं पुण्यं लभते नात्र संशयः विभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडक्षं जपमानस्तु सोमयागफलं लभेत् एकाध्यायं त्रियोनित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति ब्रह्मभूत्वा वसेत् चिरम् अध्यायश्लोकपादं वा नित्यं या पठते नरः स याति नरकं यावन्मनुकालं वसुन्धरे गीताया श्लोक